सब्सक्राइब कीजिए महाविद्या साधक परिवार ऑफिशियल चैनल को, बेल आइकॉन को प्रेस कीजिए, ऑल ऑप्शन पर क्लिक कीजिए ताकि आने वाले वीडियोस की नोटिफिकेशन आपको मिलती रहे। विष्णु अपराजिता प्रयोग बहुत प्रचंड प्रयोग है। लक्ष्मी और नरसिंह का इससे वैष्णव में बड़ी जल्दी लक्ष्मी की प्राप्ति होती है, धन की प्राप्ति होती है, रोग वोग सब हट जाता है। और त्रैलोक अपराजिता स्तोत्रम है, प्रयोग है ये, और सर्व कामना से सिद्ध होती है। 5-10 मिनट ध्यान में बैठ जाए और वैसे हिले डुले ना, ध्यान में बैठ जाए, मेरी आवाज इनके कान में आएगा। अथ अपराजिता स्तोत्रम श्री त्रैलोक्य विजया अपराजिता स्तोत्रम विनियोग। ओम नमो अपराजिताय ओम अस्या वैष्णव्या पराया अजिताया महाविद्याया वामदेव बृहस्पति मार्कंडेया ऋषि गायत्री उष्णिक अनुष्टुप बृहति छंदासी लक्ष्मी नरसिंहो देवता ओम क्लीं श्रीं ह्रीं बीजम होम शक्ति सकल मनोकामना सिद्ध्यर्थे अपराजिता विद्या मंत्र पाठे विनियोग। ओम नीलोत्पल दल श्यामां भुजंगाभरणान्वितां शुद्ध स्फटिक संकाशां चंद्रकोटि निभाननां शंखचक्रधरा देवीं वैष्णवीं परम अपराजितां बालेन्दु शेखरां देवी वरदा अभय दायिनीं नमस्तत्यं नमस्तत्यं पठेनां मार्कण्डेयो महातपाः शृणुसु मुनय सर्व कामार्थ सिद्धिदाम् असिद्ध साधनीं देवी वैष्णवीं परम अपराजिताम्। ओम नमो नारायणाय ओम नमो भगवते वासुदेवाय ओम नमो नारायणाय। सहस्र शीर्षे शिरोदावर्णशायिने शेषभोग पर्यंकाय गरुण वाहनाय अमोघाय अजाय अजिताय पीतवात्से ओम वासुदेवाय ओम संकर्षणाय ओम प्रद्युम्नाय ओम अनिरुद्धाय हयग्रीवाय मत्स्याय कूर्माय वाराय नरसिंहाय अच्युत्याय वामनाय त्रिविक्रमाय श्रीधर राम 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 वर वरद वरद वरदो भव नमोस्तुते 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 स्वाहा। ओम असुर दैत्य यक्ष राक्षस भूत प्रेत पिशाच कुष्मांडी सिद्ध योगिनी डाकनी शाकनी स्कंद ग्रहान उपग्रहान नक्षत्र ग्रहान हन हन पच पच मत मत विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शंखेन चक्रेण वज्रेण शूलेन शूलेन गदया मूसलेन हलेन भस्मी कुरु स्वाहा। ओम सहस्त्र बाहो सहस्त्र प्राणा युधाय जय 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 विजय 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 अजित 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 अमित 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 अपराजित अप्रीतत सहस्त्रनेत ज्वल ज्वल प्रज्वल प्रज्वल विश्वरूप बहुरूप मधुसूदन महावाराह महापुरुष वैकुंठ नारायण पद्मनाभ गोविंदम दामोदरम ऋषिकेशम केशवम सर्व सुरोत्सादनम सर्वभूत वशंकरम सर्वदुःख स्वप्न प्रभेदनम सर्वयंत्र प्रभंजनम सर्वनाग विमर्दनम सर्वदेव महेश्वरम सर्वबंध विमोक्षणम सर्व अहित प्रमर्दनम स्वर्जर नाशनम सर्वग्रह निवारणम सर्व पाप प्रशमनम जनार्दनम नमोस्तुते नमोस्तुते स्वाहा। विष्णुरे मनुप्रोक्तां सर्वकाम फलप्रदां सर्व सौभाग्यदां जननीं सर्व भीति विनाशिनीं सर्वेश पठितां सिद्धे विष्णो परम वल्लभां नानया सदृशं किंचित दुष्टानां नाशनं परं विद्या रहस्या कथिता वैष्णव अपराजिता पठनीया प्रशस्ता वा साक्षात् सत्गुणाश्रया। ओम शुक्लांबरं धरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। अथातः सर्व संप्रवक्ष्यामि अभया अपराजितं या शक्तिर्मां वत्स रजो गुणमयी मतां सर्वसत्वमयीं सर्वसाक्षात् मंत्रमयीं च या स्मृत पूजिता जप्त्या न्यस्ता कर्माणि योजिता सर्वकाम दुधा वत्सं शृणु वैस्त्वां ब्रवीते। य इमाम अपराजितां परम वैष्णवीं प्रतिहतां पठति सिद्धां स्मृतिं सिद्धां महाविद्यां जपति पठतिं। शृणोति स्मरतिं धारयतिं कीर्तयतिं वा तस्य अग्निर्भयं न समुद्रभयं न ग्रहभयं न चोरभयं न शत्रुभयं न शापभयं न क्लेशभयं न ग्रहणभयं न सूर्यग्रहणभयं न चंद्रग्रहणभयं न शत्रुभयं न शापभयं वा भवेत्। ओम नमोस्तुते नमोस्तुते अभे अनघे अजिते अमिते अमृते अपरे अपराजिते पठति सिद्धे जयति सिद्धे स्मरति सिद्धे एको निशिते एकाकिनी निश्चेतसि सुद्रुमे सुगंधे एकान्नशे उमे ध्रुवे अरुंधति गायत्री सावित्री जातवेदसी मानस्तोके सरस्वती धरणी धारणी सौदामणि अदिति दिति विनते गौरी गांधारी मातंगी कृष्णे यशोदे सत्यवादिनी ब्रह्मवादिनी काली कपालनी कराल नेत्रे भद्र नेत्रे सत्योपचरण करी स्थलगतम जलगतम अंतरिक्षगतम वा मां रक्ष रक्ष सर उपद्रव उपद्रभ्य स्वाहा। यस्या प्रणशेत पुष्पं गर्भो वा पतते यति मृत्यो बालको यस्या काकबंध्या च या भवेत् धारध्या इमं विद्यालिप्ते गर्भणी जीववत्सा स्यात् पुत्री स्यानुसंशय भूर्जपत्रे तुम विद्यां लिखति गन्धं एतर्दोषेण लिप्ते सुभगा पुत्रणी भवेत्। रक्षं पावनं चापि नात्र कार्य विचारणा प्रातः कुमारिका पूजा तद्दिं वाचनीयं प्रियते तु माम्। ओम अथात संप्रक्ष्यामि विद्यामपि महाबलं सर्वदुष्प्रशमनीं सर्वशत्रुशङ्करीं दारिद्र्य दुःखशनीं दौर्भाग्य दुर्भाग्य व्याधि विनाशिनीं भूत प्रेत पिशाचानां यक्ष गंधर्व राक्षसकं डाकिनी शाकिनी स्कंड कूष्माणांड च नाशिनीं महारौद्रीं महाशक्तिं सग प्रत्ययकारिणीं गोपनीयं प्रयत्ने सर्वस्व पार्वती पते ताम अहं ते प्रवक्ष्यामि सावधान श्रुतिमणाम। ओम हम हन हन काली शर काली गौरी धम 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 विद्ये आले आले ताले ताले माले माले गंधे गंधे बंदे बंदे पच पच विद्ये नाशय नाशय पापम हर हर संहारय संहारय वा तू स्वप्न नाशिनी कमल स्थिते विनायक माता रजनी संजय दुंदुभिनादे मानसवेंगे शंखनी चक्रनी गदनी वज्रनी शूलनी अपमृत्यु विनाशिनी विश्वेश्वरी द्रवणी द्रावणी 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 केशव केशव दयिते पशुपति सहिते दुंदुभिनदनी दुंदुभ मर्दनी शबरी किराती मातंगी ओम द्रम द्रम ज्रम ज्रम क्रम क्रम तुरु तुरु ओम द्रम कुरु कुरु ये मादिशंति प्रत्यक्षं परोक्षवान् तान् सर्वान् दम दम मर्दय मर्दय तापय तापय गोपय गोपय पातय पातय शोषय शोषय उत्सादय उत्सादय ब्राह्मणी वैष्णवी माहेश्वरी कौमारी वाराही नारसिंही इंद्री चामुंडे महालक्ष्मी वैनायकी ओपेंद्री आग्नेयी चंडी चंड चंड चंडी नैऋत्य वायवे सौम्य ईशाने ऊर्ध्वमहोरक्ष प्रचंड विद्ये इंद्रोपभग्नि। ओम नमो नमो देवी जय जय विजय विजय शांति स्वस्तिम स्वांति शांति कुरु स्वस्तिम कुरु तुष्टिम कुरु पुष्टिम कुरु विवर्धनी कामांकुशे कामदुधे सर्व काम वरप्रदे सर्वभूतेषु माम प्रियं कुरु कुरु स्वाहा प्रियं कुरु कुरु स्वाहा। आकर्षणी आवेशनी ज्वालामालिनी रमणी रामणी धरणी धारणी तपनी तापनी मदनी मादनी शोषणी सम्मोहनी नीलपताके महानीले महागौरी महाश्रिये महाचंद्री महासौरी महा महामयूरी महा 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 आदित्य रश्मि जानवी यम घंटे किणी किणी चिंतामणि सुगंधे सुरभे सुरासुर उत्पन्ने सर्वकाम दुधे यदता मनीषितम कार्यं तन्मत स्वाहा। ओम स्वाहा ओम भुवः स्वाहा ओम भुवः स्वाहा ओम स्वः स्वाहा ओम महा स्वाहा ओम जनः स्वाहा ओम तपः स्वाहा ओम सत्यम स्वाहा ओम भूर्भुवः स्वाहा। एवागतं पाप तत्र प्रतिगच्छन्तु स्वत्सम अमोघैषा महाविद्या वैष्णवी अपराजिता स्वयं विष्णु प्रणीता च सिद्धेन पाठत सदा एषा महाबलानां कथिता ते अपराजिता नान्या सदसि रक्षा त्रिषु लोकेषु विद्यते तमो गुणमयी। साक्षात् रौद्रीं शक्तिरियं मता। क्रातान्तोऽपि यतो भीतं पादमूले व्यवस्थिता मूलाधारे नेषेद्येतां रात्रावेञ्च संस्मरेत नीलजीतमूतशङ्काशां तद् कपिल केशिकाम् उद्धत आदित्य नेत्रत्रय विराजितां शक्ति त्रिशूलं शङ्खं च पानपात्रं च विभत्तिं व्याघ्रचर्म परिधानां किङ्कणी जालमण्डितां धावन्ती गगनस्थां पादुका हितपादकां द्रष्टा करालवदनां व्यालकुण्डलभूषितां व्यक्ताव्यक्तां नलजिह्वां भक्तिकुटिलात्मकां स्वभक्तदेशिणां रक्तं पिबन्ती पिबन्ती पानपात्रतः सप्तधातून् शोषयन्ती कुरुद्रष्ट्या विलोकनाथ त्रिशूलेन च तत् जिह्वां कीलयन्तिर्मुहुर्मुहुः पाशेन बद्धां तं साधमा नवन्तीं तन्दिके। अर्धरात्रस्य समये देवी ध्यायन् महाबलं यश यश वदेनामां जपे मंत्रं निशान्तके। ओम तस्य तस्य तथा अवस्थां कुरुते सापि योगिनी। ओम बले बले महाबले असिद्ध सिद्धि साधनी स्वाहेति अमोघां पठति सिद्धां श्री वैष्णवीं श्रीमद् अपराजितां विद्यां ध्यायेत दुःस्वप्ने दुराष्ट्रे च दुर्निर्मिते तथैव च व्यवहारे भवेद सिद्धि पठेत शीघ्र विघ्नोपशान्तये। यतत्र पाठे जगदंबिका के मया श्री सूर्य ग्रहण अवसरे विसर्ग बिंदु अक्षर में तत्सत्तु संपूर्णतम प्रयांतु में संकल्प सिद्धि तस्तु तथैव जायताम। तम तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशी महादेवाय द्वादशाय नमो नमः। ओम श्री वैष्णवी वैष्णवीं नमो नमः। ओम श्री वैष्णवीं नमो नमः। ओम श्री वैष्णवीं नमो नमः। आप लोगों को बहुत आशीर्वाद है। यह अपराजिता है, विद्या है और आप सदैव अपराजित रहें।